नमस्कार मित्राणि शुभसन्ध्या। पूर्वं वयं भिन्नभिन्नसमये तत्र संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षणपद्धतीनां सम्पर्के तु आलोचनं कृतवन्तः। अद्यापि तथैव वयं नवमभागे वयं केचन संस्कृतभाषामनोविज्ञानप्रश्नाः सन्ति पुनश्च शिक्षणपद्धतिसम्पर्कीयप्रश्नाः सन्ति। तेन सह संस्कृतभाषायाः महत्त्वसम्पर्के अपि केचन प्रश्नाः सन्ति। तान् अत्र वयं चर्चां कुर्मः। तर्हि आरम्भं कुर्मः। अद्य सायंकाले 6:00 OSSTD सम्पर्के अहम् एकं स्वतन्त्रं वीडियो निर्मितवान्। तत् अवश्यं भवन्तः पश्यन्तु। यतोहि इदानीम् OSSTD मध्ये बहु लाभदायकः अस्ति संस्कृतछात्राणां कृते। किं तत्र विशेषः अस्ति, को विशेषः अस्ति इत्यादि विषये अत्र सम्पूर्णम् उक्तवान्। अतः तत् वीडियो सर्वे अवश्यं पश्यन्तु। यथा शक्यमपि तद् वीडियो अपि शेर् अपि कुर्वन्तु, यतोहि ऐषमः सर्वकारः संस्कृतछात्राणां कृते बहु किमपि तत्र व्यवस्थां कृतवान् एव। इतोपि भवन्तः तत्र संस्कृतशिक्षकनियुक्तिसम्पर्के सूचना प्राप्तुं तु संस्कृत मीडियम् इन्स्टाग्राम् मध्ये फलो कर्तुम् अर्हन्ति। इतोपि सूचनादिकं पुनश्च PDF आदिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रवेष्टुं शक्नुवन्ति एव। आरम्भं कुर्मः एव। अधिकं चर्चां न कुर्मः। चयनात्मकश्रवणं सम्प्रति भाषाकौशलानां सम्पर्के प्रश्नः अस्ति। श्रवणकौशलं प्रथमकौशलं भवति। प्रश्नः अत्र अस्ति, चयनात्मकश्रवणस्य अन्तर्भुक्तः नास्ति। एतेषु कः चयनात्मकश्रवणस्य अन्तर्भुक्तः न भवति इति प्रश्नं करोति। समस्यामूलकः नूतनशब्दः, अत्र नूतसः इति अभवत् एव, तत्र टङ्कणदोषः भवति एव। नूतनशब्दः पुनश्च संरचनात्मकपदः अथवा अनौपचारिकः, एतेषु कः चयनात्मकश्रवणस्य अन्तर्भुक्तः न भवति इति प्रश्नमस्ति। पश्यामः चेत् श्रवणम् अस्माकं द्विविधं भवति। एकं भवति सामान्यश्रवणम्, अन्यमेकम् अस्ति चयनात्मकश्रवणं। सामान्यश्रवणस्य इति पश्यामः चेत् नाम पञ्चभागाः सन्ति। ते च वर्तन्ते पर्याप्तश्रवणं, शान्तचित्तश्रवणं, पुनश्च एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणं। तद्वदेव चयनात्मकश्रवणस्य नाम विभागाः भवन्ति समस्यामूलकः, नूतनशब्दग्रहणं, संरचनात्मकश्रवणं, व्याकरणरूपः, सन्दर्भवाक्यम्। अत्र अस्ति चयनात्मकश्रवणस्य अन्तर्भुक्तः को नास्ति। एकवारं पश्यन्तु के चयनात्मकश्रवणस्य अन्तर्भुक्ताः सन्ति इति एकवारं पश्यन्तु। प्रारम्भिकसमये समस्यामूलकः तु अस्ति एव, अतः चयनात्मकश्रवणस्य सः अंशः भवति। तदनन्तरम् अस्ति नूतनशब्दः, एतदपि भवति। पुनश्च अस्ति संरचनात्मकः, एतदपि भवति चयनात्मकश्रवणस्य, किन्तु अनौपचारिकश्रवणम् एतद् भवति सामान्यश्रवणस्य एव अन्तर्भुक्तः। अतः अत्र सम्यक् विकल्पः किं भवति, सामान्यश्रवणस्य अन्तर्भुक्तः अस्ति, अतः सम्यक् विकल्पः भवति अनौपचारिकश्रवणम् इति। परवर्ति प्रश्नं प्रति गच्छामः। संस्कृत आयोगस्य निर्माणं कदा अभवत्। संस्कृतभाषायाः विकासार्थं केन्द्रसर्वकारेण संस्कृतभाषा आयोगं निर्माणं करोति। किमर्थम् इत्युक्ते प्रत्येकभाषायाः विकासार्थम् अस्माकं प्रदेशे अस्माकं देशे क्षम्यताम् अस्माकं देशे ये केऽपि प्रादेशिकभाषाः सन्ति, प्रादेशिकभाषाः कस्यचित् प्रदेशस्य भाषा अस्ति, किन्तु संस्कृतं कस्यपि प्रदेशस्य भाषा नास्ति। एतस्मात् कारणात् केन्द्रसर्वकारः एव किं करोति, संस्कृत आयोगस्य निर्माणं करोति। एतावत् संस्कृत आयोगत्रयम् एतावत् अभवत् एव। अतः संस्कृत आयोगस्य निर्माणं कदा अभवत्, 1856 अथवा 1956, 1954 अथवा किमपि न। अत्र पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति, प्रथमसंस्कृत आयोगस्य निर्माणं भवति 1956 तमवर्षे एव। 1956 तमवर्षे एव प्रथमसंस्कृत आयोगस्य निर्माणं भवति। तस्मिन् समये तस्य आयोगस्य मुख्यः आसीत् सुनीता चटर्जी इति। सुनीता चटर्जी संस्कृत आयोगस्य एव प्रमुखः आसीत्। कदाचित् प्रश्नः भवितुम् अर्हति एव। परवर्ती प्रश्नः अस्ति, तृतीयप्रश्नः भवति, द्वितीयसंस्कृत आयोगस्य निर्माणं कदा अभवत्। यथा प्रथमसंस्कृतायोगविषये तु वयं चर्चितवन्तः। प्रथमसंस्कृतायोगो 1956 तमवर्षे अभवत्, तस्यापि मुख्यः आसीत् सुनीता चटर्जी। किन्तु द्वितीयसंस्कृत आयोगस्य निर्माणं कदा भवति, 1986, 87, 2005, 6, 2009, 10 अथवा 2014, 15। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। द्वितीयसंस्कृत आयोगस्य निर्माणं कदा भवति, अत्र समीचीन उत्तरं भवति, द्वितीयसंस्कृत आयोगस्य निर्माणं भवति 1914, 15 तमवर्षे एव। एतस्य कदाचित् प्रश्नः अपि आगच्छति एव, द्वितीयसंस्कृत आयोगविषये तथा चर्चा अपि न भवति, यद्यपि तथापि कुत्रचित् अपि प्रश्नः आगच्छति, द्वितीयसंस्कृत आयोगस्य मुख्यः कः आसीत्। तत्र भवन्तः वक्तुं शक्नुवन्ति एव, सत्यव्रत शास्त्री इति। महोदय भवति सत्यव्रत शास्त्री। केवलं सत्यव्रत शास्त्री महोदय आयोगस्य मुख्यः आसीत् इति न,
साहित्य अकादमी द्वारा अपि पुरस्कृता आसीत् पुनश्च ज्ञानपीठ पुरस्कारेण अपि पुरस्कृता आसीत्। अतः द्वितीय संस्कृत आयोगस्य निर्माणं यदा कांग्रेस सर्वकारपक्षतः भवति 2014-15 तम वर्षे, तस्मिन् समये तस्य मुख्यः आसीत् सत्यव्रत शास्त्री महोदयः। परवर्ती प्रश्नं प्रति गच्छामः। तद्वदेव अस्ति अयं प्रश्नः संस्कृतशिक्षासम्पर्के एव अस्ति अधिकाधिकः। नूतनशिक्षानीत्यानुगुणं संस्कृतपाठनाय STS प्रयोगस्य कः अभिप्रायः इति भवन्तः सम्पूर्णं तद् दृष्टवन्तः नूतनशिक्षानीतिं। नूतनशिक्षानीतिमध्ये एकं शब्दस्य बाहुवारं प्रयोगः भवति STS इत्युक्ते किम् इति प्रश्नं करोति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति एव। STS इति शब्दस्य को अर्थः सिम्पल् टु संस्कृत, संस्कृत टु सिम्पल्, संस्कृत थ्रो संस्कृत, संस्कृत टु संस्कृत। अत्र समीचीनम् उत्तरं ये जानन्ति ते वक्तुं शक्नुवन्ति एव। STS इति शब्दस्य नूतनशिक्षानीतिमध्ये प्रयोगस्य कः नाम लाभः आसीत्, किं कः अभिप्रायः आसीत्, अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति। STS इति शब्दस्य अर्थं भवति संस्कृत थ्रो संस्कृत इत्युक्ते संस्कृतं संस्कृतमाध्यमेन पाठनम् एव अस्माकं नूतनशिक्षानीतेः एव तत्र नियमः एव आसीत्। अतः समुचितविकल्पः अस्ति संस्कृत थ्रो संस्कृत इति STS। परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकं। तद्वदेव परवर्ती प्रश्नः पुनश्च भवति नूतनशिक्षानीत्यनुगुणं संस्कृतपाठनस्य SCS प्रयोगस्य कः अभिप्रायः। यथा STS वयं दृष्टवन्तः। STS किम् आसीत् तत्र संस्कृत थ्रो संस्कृत, संस्कृतं संस्कृतमाध्यमेन पाठनीयम् इति नियमः आसीत्। तदनन्तरम् एव शिक्षकाणां प्रशिक्षणं प्रचलति एव, पाठ्यपुस्तकानां निर्माणं प्रचलति, परीक्षाव्यवस्था एवं परिवर्तनं भवति। तदनुगुणम् अत्र किं प्रश्नं करोति, कः प्रश्नः करोति, STS इति शब्दस्य कः अभिप्रायः इति। नूतनशिक्षानीति अनुगुणं संस्कृतपाठनाय SCS इति प्रयोगस्य कः अभिप्रायः। स्टाफ सिलेक्शन कमीशन ऑफ संस्कृत, सिंपल स्टैंडर्ड संस्कृत, सिंपल सिलेक्शन संस्कृत, संस्कृत सिलेक्शन कमीशन। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। SSC इति शब्दस्य अत्र कः अभिप्रायः इति। अत्र SSC इति शब्दस्य अर्थं भवति सिंपल स्टैंडर्ड संस्कृत, अर्थात् सरलं व्यवहारयुक्तं संस्कृतस्य प्रयोगार्थं तत्र एव चर्चा भवति एव। नूतनशिक्षानीतिमध्ये सरलं पुनश्च व्यवहारयुक्तं संस्कृतस्य निर्माणार्थम् अत्र अधिकाधिका चर्चा भवति, सिंपल स्टैंडर्ड संस्कृत इति। परवर्ती समये परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति अनुवाद मुख्यतः कतिविधः इति। अनुवादसम्पर्के अहं स्वतन्त्रं वीडियो अपि निर्मितवान्। यदि सम्भाव्यस्थाने यदि भवन्तः इच्छन्ति चेत् पश्यन्तु, यतोहि अनुवादसम्पर्के बहूनां संशयः भवति। अनुवादं मुख्यतः कतिविधः, कुत्रचित् चतुर्विधं लिखितं भवति, कुत्र त्रिविधं भवति। अहं तु बहुवारमपि द्विविधम् इति उक्तवान्। एतस्मिन् विषये द्विविधम् अथवा चतुर्विधम् एतस्मिन् विषये अपि अहं स्पष्टतां कृतवान् एव। प्रश्नः अत्र अस्ति अनुवादं मुख्यतः कतिविधम् इति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अनुवादं मुख्यतः कतिविधं भवति पश्यामः चेत् अनुवाद अस्माकं मुख्यतः द्विविधं भवति एव। अत्र सम्यक् विकल्पम् एकं स्मरणे स्थापयन्तु। अनुवाद मुख्यतः द्विविधम् अस्ति। एकं भवति किम् आख्यरिक अनुवाद, द्वितीयम् अस्ति अनुकृति इति। एतत् मम कथनस्य द्विविधम् इति कथनस्य अभिप्रायः एवं भवति। एतद् अस्माकं यत् संस्कृतभाषाशिक्षण शिक्षादानपद्धति सर्वकारपक्षतः आगच्छति, ओडिया सर्वकारपक्षे, तत्र 100 पृष्ठसङ्ख्या अस्ति। तत्र सम्यक् रूपेण उल्लिखितः अस्ति यत् अनुवाद द्विविधम् इति। एकम् आख्यरिक एवं तत्र साक्षात् नाम उल्लिखितः एव अस्ति। अतः एतद् अस्माकं सर्वदा ग्रहणीयं भवति। अन्यथा किं भवति, यदि भिन्नभिन्नपुस्तकेषु यत् किमपि लिखितं भवति, कदाचित् यदा तद्वयं यदि चैलेंज कुर्मः तस्मिन् समये ते न स्वीकुर्वन्ति। अतः अनुवादं मुख्यतः कतिविधम् इति प्रश्नः आगच्छति चेत् तत्र भवन्तः लिखितुं शक्नुवन्ति। अनुवादं मुख्यतः द्विविधम्, एकमस्ति आख्यरिक अनुवाद, अन्यम् एकं भवति अनुकृति इति। आख्यरिक इत्युक्ते अक्षरं दृष्ट्वा एव लेखनं, तत्र यथा अक्षरम् अस्ति तस्य अनुकरणं कृत्वा साक्षात् लेखनीयं, तद् अस्ति आख्यरिक इति। यत्र यथा वर्णनम् अस्ति अत्र तथैव। अनुकृति इति तत्र सामान्य परिवर्तनं कृत्वा अनुवादः करणीयमेव। अस्तु, अग्रे गच्छामः परवर्ती प्रश्नं प्रति। यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्। नाम भाषामनोविज्ञानसम्पर्कात् अस्ति। यदि भवान् एकः शिक्षकः, भवतः कक्षायां यदि कश्चन छात्रः उत्तरं वक्तुं समर्थो न भवति तस्मिन् समये मम दायित्वं किम् इति प्रश्नं करोति एव। पश्यामः चेत् तत्र समुचितविकल्पः भवति। यदि कक्षायां कश्चित् छात्रः अस्ति, सः यदि उत्तरं वक्तुं समर्थो न भवति तस्मिन् स्थाने मम दायित्वं किं, नाम अहं तत् उत्तरस्य न कथनस्य कारणं किं ज्ञातुम् अहं प्रयासं करिष्यामि। सः उत्तरं न वदति अतः अहं स्वयम् उत्तरं न वदिष्यामि। सः उत्तरं न उक्तवान् अतः तस्मै शारीरिकदण्डमपि न दातव्यं।
अन्यान् छात्रान् साक्षात् उत्तरं वक्तुमपि अस्माकं न वक्तव्यं, तस्य उत्तर न कथनस्य कारणं किमस्ति तदेव अस्माकं प्रारम्भिकसमये ज्ञातव्यमेव। अतः सम्यक् विकल्पत्र किमस्ति, छात्रस्य अनुत्तरस्य कारणम् अस्माकं प्रारम्भिकसमये ज्ञातव्यमेव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। शिक्षायाः प्रमुखाः अङ्गाः के? अत्र प्रश्नम् एकवारं पश्यन्तु। एतादृशप्रश्नं पूर्वम् अहम् एकम् अर्थात् ह्यस्तन सायङ्काले अहं स्थापितवान् आसम्। शिक्षायाः प्रमुखाः अङ्गाः के? पाठ्यक्रमः, शिक्षकः, विद्यार्थी, सर्वे। शिक्षायाः के प्रमुख अंगाः सन्ति इति प्रश्नं करोति एव। पाठ्यक्रमः भवितुमर्हति अथवा शिक्षकः अथवा विद्यार्थी अथवा सर्वे। पश्यामः चेत् अत्र समुचितविकल्पः भवति शिक्षायाः प्रमुख अंगः भवति पाठ्यक्रमः भवितुमर्हति, शिक्षकः भवितुमर्हति, विद्यार्थी भवितुमर्हति। अतः सम्यक् विकल्पः तत्र सर्वे इति भवति। यदि तत्र सर्वे इति स्थाने यदि अन्य कमपि भवति चेत् तस्मिन् स्थाने वयं पाठ्यक्रमः इति चेतुं शक्नुमः एव। किन्तु यतोहि अत्र सर्वे सन्ति एव शिक्षा प्रमुख अङ्गः इति पुनश्च प्रश्नं करोति के इति बहुवचनं प्रश्नः अस्ति, अतः तदनुगुणम् अत्र सम्यक् विकल्पः किं भवति, सर्वे इति एव भवन्ति। इमे सर्वे एव शिक्षायाः केचन अङ्गाः सन्ति एव। परवर्ती नवमं प्रश्नं पश्यन्तु। आगमनविधेः प्रयोगः भवति। आगमनविधेः प्रयोगः अधिकाधिकं कुत्र भवति? भाषाशिक्षणे, इतिहासशिक्षणे, व्याकरणशिक्षणे, काव्यशिक्षणे। इतिहासशिक्षणे का पद्धतिः अथवा का पद्धति प्रचलति तस्मिन् विषये तु मम तथा ज्ञानं नास्ति। काव्यशिक्षणे तु अन्वयपद्धति, भाषाशिक्षणे अधिकाधिकम् अस्माकं प्रत्यक्षपद्धतिं नाम परिचालयितुं शक्नुमः एव। किन्तु व्याकरणशिक्षणे एव आगमनपद्धतिः प्रचलति एव। आगमनपद्धतेः एव अन्य एकं नाम अस्ति आरोहपद्धतिः इति। एतस्य अन्य एकं नाम भवति आरोहपद्धतिः। पूर्वं यत् स्क्रीन् आसीत् मध्ये सत्रद्वयं स्वीकृत्य तत्र लेखने क्लेशः आसीत्, तत्र स्क्रीन् इदानीं परिवर्तितम्। अतः अत्र सम्यक् लेखनं भवति, अत्रापि लेखनद्वारापि सम्यक् सर्वेषां दर्शनं भवति इति चिन्तयामि। आगमनविधेः अन्य नाम अस्ति आरोहपद्धतिः इति। तद्वदेव आगमनविधेः वैकल्पिकविधिः भवति एव। वैकल्पिक इति वक्तुं न शक्नुमः, तस्य विपरीतविधिः भवति निगमनविधिः इति। निगमनविधेः अन्य एकं नाम भवति अवरोहविधिः। अस्तु, आगमनविधिद्वारा कस्य पाठनं भवति इत्युक्ते तत्र व्याकरणशिक्षादानं प्रचलति। आगमनविधिसम्पर्के अहं स्वतन्त्रं रूपेण एकं वीडियो निर्मितवान्, तद् भवन्तः अपि द्रष्टुं शक्नुवन्ति एव। परवर्ती प्रश्नः अस्ति। अयं प्रश्नः तु अहं बहुवारं पृष्टवान् एव, न बहुत्र स्थापितवान् एव, अतः उत्तराणि भवन्तः स्वयमेव वदन्तु। भवतः मते शिक्षायाः कस्य क्षेत्रस्य समस्या सर्वत्र महत्त्वपूर्णा भवति? प्राथमिकक्षेत्रस्य, उच्चशिक्षाक्षेत्रस्य, माध्यमिकक्षेत्रस्य, तकनीकिक्षेत्रस्य। नाम कुत्र शिक्षायाः समस्या अधिकाधिका अस्ति एव, तस्य समाधानम् अपि अस्माकं सर्वदा करणीया। तत्र सम्यक् विकल्पः भवति प्राथमिकस्तरे। यदि प्राथमिकस्तरे अस्माकं शिक्षाव्यवस्था सम्यक् नास्ति तर्हि उच्चमाध्यमिकक्षेत्रे अपि शिक्षायाः व्यवस्था सम्यक् न भवति। प्राथमिकस्तरे न भवति, माध्यमिकस्तरे अपि शिक्षायाः व्यवस्था सुदृढा न भवति। माध्यमिकस्तरे न भवति चेत् उच्चमाध्यमिकस्तरे अपि समस्या भवति। अतः अन्तिमे गत्वापि सा शिक्षा अथवा तस्य शिक्षायाः ये छात्रः तत्र शिक्षाग्रहणं कृतवान् तस्यापि लाभदायकशिक्षा न भवति। अतः सम्यक् विकल्पः प्राथमिकशिक्षा इति भवति एव। परवर्ती प्रश्नः अस्ति। विद्यालये शिक्षकात् शिशुगीतानि, अभिनयगीतानि, विभिन्नाः कथाः, श्लोकात् छात्राणां किं ज्ञानं वर्धयति? शून्यस्थाने एवं लघु अभवत् एव, शून्यस्थानं विशालं भवेत् एव। विद्यालये शिक्षकः किं करोति? लघु लघु गीतानि गायति, मम माता देवता, लघुगीतमस्ति एव। अभिनयगीतानि गायति, चटक चटक, एतादृशानि लघु लघु गीतानि गायति। पुनश्च भिन्न भिन्न कथा, पञ्चतन्त्रात्, हितोपदेशात् कथा वदति, श्लोकः अपि वदति। अनेन छात्राणां कस्य वर्धनं भवति? पठनकौशलस्य, श्रवणकौशलस्य, भाषणकौशलस्य, लेखनकौशलस्य। पश्यामः चेत् अत्र यदि सम्यक् उत्तरं भवति, यतोहि शिक्षकः वदति अतः छात्राणां श्रवणकौशलस्य विकासः भवति एव। अतः समुचितविकल्पः अत्र किं भवति? श्रवणकौशलस्य इति। नाम श्रवणं भवति छात्रस्य, अतः श्रवणकौशलम् इति वक्तुं शक्नुमः एव। परवर्ती प्रश्नः अस्ति। विदेशीयभाषाणाम् अध्यापनाय कुत्र व्याकरण अनुवादपद्धतिः समुद्धृता? प्रारम्भिकसमये कुत्र व्याकरण अनुवादपद्धत्याः आरम्भः भवति इति अत्र प्रश्नं करोति। यूरोपीयदेशेषु, अमेरिकायां, भारते, उत्कले। प्रारम्भिकसमये व्याकरण अनुवादपद्धतिः यदि प्रारम्भः भवति तस्य कारणं भवति यूरोपीयदेशे। यूरोपीयदेशे एव प्रारम्भिकसमये व्याकरण अनुवादपद्धतेः प्रारम्भः भवति। परवर्ती समये सा पद्धतिः भारतम् आगच्छति। तस्य नाम अपि परिवर्तनं भवति, भण्डारकरपद्धतिः इति। तस्य कारणं किम् अस्ति? नाम
मेकाल् भारते मेकाल् शिक्षा यदा प्रचलति मेकाल् शिक्षा आरम्भः यदा भवति तस्मिन् समये एव किं भवति भारते अनुवादशिक्षा या आरम्भः भवति नाम तत्र डाक्टर् गोपालकृष्ण भण्डारकर महोदय एव भारते व्याकरण अनुवादपद्धतिः आरम्भः करोति अतः तस्य नाम्ना एव भवति व्याकरण अनुवादपद्धतिः। परवर्ती प्रश्नः अस्ति खण्डान्वय पद्धत्यां कर्तृपदसम्बन्धान् पदान् अन्वेषणाय कः प्रश्नः समीचीनं भवति इति प्रश्नं करोति एव। व्याकरण अनुवाद खण्डान्वय पद्धतिः तु भवन्तः जानन्ति एव खण्डान्वय पद्धतिः नाम अत्र अस्माकं अन्वय पद्धतिं पद्यपाठनाय एव चलति किं खण्डान्वय पद्धतिः पुनश्च दण्डान्वय पद्धतिः। दण्डान्वय पद्धत्यां किं भवति सम्पूर्णं काव्यं गद्यरूपेण वक्तव्यं यत् खण्डान्वय पद्धत्यां किं भवति तत्र प्रश्नोत्तरमाध्यमेन प्रचलति अतः अत्र प्रश्नं करोति खण्डान्वय पद्धत्यां कर्तृपद एतत् स्मरणे स्थापयन्तु कर्तृपदस्य अन्वेषणार्थं कः प्रश्नः समीचीनः अस्ति कः पठति किं पठति कुत्र पठति कदा गमिष्यति समीचीनम् उत्तरं किं भवति अत्र भवन्तः वक्तुं शक्नुवन्ति एव अत्र सम्यक् विकल्पः भवति कः पठति इति किम् इति कथनेन अत्र कर्मपदस्य आगमनं भवति एव कुत्र इति पृच्छामः चेत् सप्तमविभक्तियुक्तप्रथमः अस्ति कस्मिन् स्थाने कदापि समय इति भवति किन्तु कः पठति इति प्रश्नकरणेन तत्र कर्तृपदस्य एव स्वयमेव उत्तरं तत्र आगच्छति कर्तृपदम् अत्र किम् अस्ति तदेव आगच्छति एव। परवर्ती प्रश्नं प्रति गच्छामः चतुर्दश प्रश्नः अस्ति तत्सत्त्वे तत्सत्त्वं एतत् किम् अस्ति इत्युक्ते एतत् भवति अन्वयः इति। परवर्ती प्रश्नः पश्यन्तु कविभिः काव्यस्य परिभाषा लक्षणानि च उक्तानि अधस्तनेषु असमीचीनं निरूपयत वाक्यं रसात्मकं काव्यं रीतिरात्मकाव्यस्य अत्र सन्धिः भवति रीतिः आत्मकाव्यस्य इति अपादः पदसन्तानः काव्यम् आख्यायिका कथा रमणीयार्थं प्रातिपादिकशब्दः काव्यम्। अत्र पश्यन्तु कविता संदर्भे वाक्यत्रयम् उल्लिखितम् अस्ति पद्यसम्पर्के एकमस्ति वाक्यं रसात्मकं काव्यं रीतियात्मकाव्यस्य पुनश्च रमणीयार्थं प्रतिपादिकः शब्दं काव्यम् इति। अतः अत्र काव्यस्य लक्षण अथवा परिभाषानुगुणम् एतत् त्रयं सम्यक् भवति अतः अत्र सम्यक् उत्तरं भवति एतद् गद्यसम्पर्कः अस्ति अपादः पदसन्तानः काव्यम् आख्यायिका कथा अतः सम्यक् विकल्पः अत्र सी विकल्पः भवति एव। परवर्ती प्रश्नः अस्ति कस्मिन् विज्ञाने योग्यता आकांक्षा आसक्तीनां निरूपणं क्रियते ध्वनिविज्ञाने वाक्यविज्ञाने पदविज्ञाने अर्थविज्ञाने कस्मिन् विज्ञाने किं भवति वाक्यस्य योग्यता अत्र वाक्यम् इति अहं त्यक्तवान् एव तत्र टङ्कणदोषे एव कस्मिन् विज्ञाने वाक्यस्य योग्यता आकांक्षा आसक्ति इत्यादीनां विषये निरूपणं भवति ध्वनिविज्ञाने एतत् न भवति यतो एतत् ध्वनिः केवलं श्रवणयुक्तम् अस्ति अतः सम्यक् विकल्पः तत्र किं भवति वाक्यविज्ञाने इति वाक्यस्य आकांक्षा भवति वाक्यस्य योग्यता भवति यथा हस्ति उड्डयति अत्र वाक्यस्य आकांक्षा एव नास्ति अतः वाक्यविज्ञाने एव एतत् योग्यता आकांक्षा आसक्ति इत्यादीनाम् एव निरूपणं भवति अतः पदविज्ञानम् इति अशुद्धम् अस्ति अर्थविज्ञानम् इति अपि अशुद्धं भवति अतः सम्यक् विकल्पः किम् अस्ति वाक्यविज्ञाने इति। परवर्ती प्रश्नः पश्यन्तु केन विचारग्रहणं भवति विचारग्रहणं निमित्तं विकल्पान् पश्यन्तु विचारग्रहणनिमित्तं किं भवति भागद्वयं भवति एकं भवति श्रवणम् अन्यम् एकमस्ति पठनम् अतः पठनेन अथवा पाठनेन लेखनेन अथवा लेखनं विचार अभिव्यक्तिनिमित्तं भाषणं लेखनं भवति विचारग्रहणार्थं पठनं श्रवणं भवति अत्र प्रश्नं करोति केन विचारग्रहणं भवति पठनेन पाठनं लेखनेन लेखनम् इति पश्यामः चेत् अत्र समुचितविकल्पः भवति पठनम् इति पठनेन किं भवति क्षम्यतां पठनेन किं भवति विचारग्रहणं भवति पाठनेन विचार अभिव्यक्ति भवति एतद् अवगच्छन्तु एव पाठनेन विचार अभिव्यक्ति भवति किन्तु विचाराणां ग्रहणं कुत्र भवति न पठनेन एव स्वयं यदा सः पठति तदा सः विचारग्रहणं करोति पाठनेन न भवति इति न पाठनद्वारा अपि बुद्धेः विकासः भवति ज्ञानस्य वर्धनं भवति पाठनद्वारा अपि विचारग्रहणं भवति किन्तु पठनद्वारा अधिकविचारग्रहणं भवति। परवर्ती अष्टादश प्रश्नं पश्यामः व्याघ्री यथा हरेत् पुत्रान् द्रष्टाभ्यं न च पीडयेत् एतद् अनुसारं छात्राणां ज्ञानं वर्धयेत् श्रवणं पठनं भाषणं लेखनं
सम्यक् विकल्प यदि अत्र पश्यामः एतद् भवति सन्दर्भात्मक भाषणम् इत्युक्ते अत्र भवति भाषणम् इति भाषणस्य एव व्याघ्रियता हरेत् पुत्रान् द्रष्टाभ्यं न च पीडयेत् अत्र एतत् वाक्यस्य अर्थं बहुजनाः न अवगच्छन्ति यदा व्याघ्री किं करोति सो पुत्रं नीत्वा गच्छति कुत्र स्थापयति द्रष्ट इत्युक्ते दन्तानां मध्ये स्थापयित्वा गच्छति तस्मिन् समये तस्य पुत्रम् अपि पीडा अपि न भवति तद्वदेव अस्माकमपि भाषणं तद्वदेव भवेत् तत्र विकल्पान् प्रयोगं कर्तुं शक्नुमः किन्तु अशुद्धता न भवेत् अतः सम्यक् विकल्पः भवति भाषणम् इति परवर्ती प्रश्नः अस्ति आकारेण स इकारस्य मेलनेन एकारदेशः भवति आ प्लस् इ इज इक्वल टू ए इति उक्त्वा महायुक्त इन्द्र महेन्द्र इति शिक्षकः वदति अत्र का पद्धतिः व्याकरणपाठनस्य एका पद्धतिः अस्ति एव अतः अन्वयपद्धतिः न भवति प्रत्यक्षपद्धतिः अपि न भवति अतः सम्यक् विकल्पः किं भवितुमर्हति आरोह अथवा अवरोह पश्यामः चेत् सम्यक् विकल्पः अत्र किं भवति अवरोह पद्धतिः यतोहि किं भवति अवरोह पद्धत्यां प्रारम्भिकसमये सूत्रम् आगच्छति अत्र तद्वदेव अस्ति प्रारम्भिकसमये सूत्रस्य अर्थम् अत्र वदति आकारेण स इकारस्य मेलनम् एकार आदेशः भवति तत् सूत्रस्य परिभाषा भवति अनन्तरं तत्र पुनः आ प्लस् इ इति वदति अनन्तरं महा प्लस् इन्द्र महेन्द्र इति वदति एतद् उदाहरणमस्ति महा प्लस् इन्द्र उदाहरणं यदि प्रारम्भे आगच्छति तद् भवति आरोह पद्धतिः इति अतः अत्र सम्यक् विकल्पः किं भवति अवरोह पद्धतिः इति समुचितविकल्पः अवरोह पद्धतिः भवति एव परवर्ती प्रश्नः अस्ति हर्वट् महोदयानां पाठ्ययोजनायाः निर्माणने पञ्चसोपानानि स्थिरीकृतानि कः तस्य योजनायाः अन्तर्गतं न भवति इत्युक्ते अत्र हर्वटीय महोदयस्य पाठ्ययोजनायाः अन्तर्भुक्तः कः नास्ति प्रस्तावना अथवा प्रस्तुतीकरणं तुलना अमूर्तीकरणं सामान्यीकरणम् अथवा प्रयोगः अनुप्रयोगः पश्यामः चेत् अत्र सम्यक् विकल्पः भवति एव अत्र सम्यक् उत्तरम् अस्ति उद्देश्यलेखनम् इति उद्देश्यकथनमेव लेखनमेव अत्र अंशभुक्तं न भवति अन्यं सर्वमेव तुलना प्रस्तावना पुनश्च प्रयोग अनुप्रयोग सामान्यीकरणम् एते सर्वे एव तस्य अंशाः सन्ति किन्तु उद्देश्यलेखनम् इति तस्य अंशः न भवति मित्राणि एतद् अद्यतनसत्रमासीत् यत्र वयं संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतभाषायाः महत्त्वं शिक्षणपद्धतीनां सम्पर्के प्रश्नान् आलोचितवन्तः अग्रिमसत्रे इतोपि आलोचयामः तावत्पर्यन्तं विरमामि जेतु भारतं वदतु संस्कृतं वन्दे मातरं धन्यवादः मित्राणि नमस्कारः शुभरात्रिः